श्री शिवमहिम्न स्तोत्र श्री पुष्पदंत उवाच महिम्नः पारं ते परम विदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमति परिणामावधिगृह्णन् ममापीश स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वरवाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत् जगदुदय रक्षा प्रलयकृत त्रयी वस्तु व्यस्तं त्रिसु गुणाभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहेके जडधियः किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यनवसरदुस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम् अजन्मानो लोकः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव मोहोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीयत्तव वरदतन्त्रोपकरणं सुरास्तां तां रिद्धिं दधति भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चिद् ब्रूते सकलमपरस्त्वं ध्रुवमिति परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्नेमि त्वां न खलु ननु दृष्टा मुखरता त्वात्मानं यतनाद्यदुपरि विरञ्चिर्हरिरधः परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्ति श्रद्धा भर गुरु गृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां त्वयि किमनुवृत्तिर्न फलति अयतनादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहो न भृतरणकण्डोपरवशान् शिरः पदमश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्तेस्तिपुरहर विस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदङ्घ्रिं सूत्राम्णो वरद परमोच्चैरपि सति अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः
न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड शयचकित देवासुरकृपा विधेयस्यासीद्यस्त्रिनयन विषं संहृतवतः सकल्माषः कंठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः शपश्यन्नीशत्वामितरसुरसाधारणमभूत् स्मरः स्मरताव्यात्मा न हि शिशुपथ्यः परिभवः महीपादाघाताद्व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्द्योस्थं यात्यनिभृतजटाताडिततटाम् जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूताम् वियद्व्यापीतारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलविलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिम दिव्यं तव वपुः रथः शोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथांगे चंद्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधेयः क्रीडन्त्यो न खलु परतन्त्रः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोः यदेको नेतस्मिन्निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवं श्रुतौ श्रद्धां बद्धा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः कृतुपरितधीशस्तनुभृतां ऋषीणामार्त्विज्यं शरणदशसस्यः सुरगणाः कृतोभ्रेशस्त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय हि मखाः सतां वर्त्म्य त्यक्त्वा श्रुतिसमधिगम्यं सह भुवं कृणामप्युन्मूल्य स्वजनविषयस्नेहगुणितां द्विजः कृन्तन् पादे पितरमपराद्धं त्वयि विभो मनुष्यत्वं सद्यस्त्रिदश परिणामेन विजहौ प्रजानाथं नाथ प्रसमभिकं स्वां दुहितरं गतं रोहितभूतां रिरमयि सुमृष्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेद्यापि त्यजति न मृगव्याधरभसः स्वलावण्या संसाधृतधनुसमज्ञाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरत देहार्धघटनात् अवैति त्वामद्धा बत वरद मुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहर पिशाचः सहचराः चिताभस्मालेपः स्रगपिन्द्रिककोटिपरिकरः अमङ्गल्यं शीलं तव भवतु नामेवमखिलं तथापि स्मतॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्षित्
ते सविधमविधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः यदालोक्याह्लादं हृद इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरम् न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैर्वर्णे स्त्रिभिरभिदत्तीर्ण विकृतिं तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोग्रः स च महास् तथा भीमेशानाविति दधिभिनानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मे धाम्ने प्रणिहितनमस्योऽस्मि भवते नमो नेदिष्टाय प्रियवरदविष्टाय च नमः नमः शोदिष्ठाय स्मरहरमगिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तभवाय नमो नमः जनसुखकृते सत्तोद्रिक्तो मृडाय नमो नमः प्रबलतमसे तत्संहारे हाराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्भिः इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् वपुः प्रादुर्भावादनुतमितदं जन्मनि पुरा पुरारेण क्वापि क्षणमपि भवन्तं प्रणतवान् नमनमुक्तः सम्प्रत्यहमलनुरग्रेप्यनति मां नितिशक्ष्यन्तव्यं तदिदमपराधद्वयमपि असितगिरिसमं शात्कज्जलं सिन्धुपात्रे सुरतरुवर्षाखालेखनी पत्रमुरवी यदि लिखति गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेः ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तं स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकः क्रियाः महिम्नः स्तवपाठस्य कलां नार्हन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराजः शशिधरवरमौलिर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षि दिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीकं किन्नरः स्तूयमानः श्रवणमिदमघोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारि शिवमीश्वरवर्णनं
इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल विषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममापीश स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वरवाचीने पतति न मनः कस्य न वचः मधुस्फीतावाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत् जगदुदयरक्षा प्रलयकृत त्रयी वस्तु व्यस्तं त्रिसृषु गुणाभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहेके जडधियः किमिह किं कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्केश्वर्ये त्वय्यनवसरदुस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम् अजन्मानो लोकः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव मोहोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीय तव वरदतन्त्रोपकरणं सुरास्तां तां रिद्धिं दधति भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चिद् ब्रूते सकलमपरस्त्वं ध्रुवमिति परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्नेमि त्वां न खलु ननु दृष्टा मुखरता त्वात्मानं यतनाद्यदुपरि विरञ्चिर्हरिरधः परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्ति श्रद्धा भर गुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां त्वयि किमनुवृत्तिर्न फलति अयतनादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहून् भृतरणकण्डोपरवशान् शिरः पदमश्रेणी रचितचरणाम्भोरुहबले
स्थिरायास्त्वद्भक्तेस्त्रिपुरहर विस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदङ्घ्रिं सूत्राम्णो वरद परमोच्चैरपि सति अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड शयचकित देवासुरकृपा विधेयस्यासीद्यस्त्रिनयन विषं संहृतवतः सकल्माषः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः शपश्यन्निषत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि शिशुपथ्यः परिभवः महीपादाघाताद्व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्द्योस्थं यात्यनिभृतजटाताडिततटाम् जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूताम् वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलविलयं तेन कृतमिति अनेनैवोन्नेयं धृतमहिम दिव्यं तव वपुः रथः शोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथांगे चंद्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधेयः क्रीडन्त्यो न खलु परतन्त्रः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलम् गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवम् श्रुतौ श्रद्धां बद्धा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपरितधीशस्तनुभृताम् ऋषीणामार्त्विज्यं शरणदशसस्यः सुरगणाः क्रतुभ्रेशस्त्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय हि मखाः सतां वर्त्म्य त्यक्त्वा श्रुतिसमधिगम्यं सह भुवम् कृणामप्युन्मूल्य स्वजनविषयस्नेहगुणितां द्विजः कृन्तन् पादे पितरमपराद्धं त्वयि विभो मनुष्यत्वं सद्यस्त्रिदश परिणामेन विजहौ प्रजानाथं नाथ प्रसमभिकं स्वां दुहितरम् गतं रोहितभूतां रिरमयि सुमृष्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलावण्यासंसाधृतधनुसमज्ञाय तृणवत्
पुरः प्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रेणं देवी यमनिरत देहार्धघटनात् अवैति त्वामद्धा बत वरद मुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहर पिशाचः सहचराः चिताभस्मालेपः स्रगपिन्द्रिककोटिपरिकरः अमङ्गल्यं शीलं तव भवतु नामेवमखिलं तथापि स्मतॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविधमविधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः यदा लोक्याह्लादं हृद इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरं न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैर्वर्णे स्त्रिभिरविदत्तीर्ण विकृतिं तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोग्रः स च महास् तथा भीमेशानाविति दधिविनानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मे धाम्ने प्रणिहित नमस्योऽस्मि भवते नमो नेदिष्टाय प्रियवरदविष्टाय च नमः नमः शोदिष्ठाय स्मरहरमगिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्ता भवाय नमो नमः जनसुखकृते सत्तोद्रिक्तो मृडाय नमो नमः प्रबलतमसे तत्संहारे हाराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशवश्यं क्वचेदं क्वच तव गुणसीमोल्लङ्घिनी शश्वदृद्भिः इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् वपुः प्रादुर्भावादनुतमितदं जनमनि पुरा पुरारेण क्वापि क्षणमपि भवन्तं प्रणतवान् नमनमुक्तः सम्प्रत्यहमलनुरग्रेप्यनन्ति मां नितिशक्ष्यन्तव्यं तदिदमपराधद्वयमपि असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवर्षाखालेखनी पत्रमुरवी यदि लिखति गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेः ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तं स्तोत्रमेतच्चकार अहर हर नवद्यं धूर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकः क्रियाः महिम्नः स्तवपाठस्य कलां नार्हन्ति षोडशीं
कुसुमदशननामा सर्वगन्धर्वराजः शशिधरवरमौलिर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षि दिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीकं किन्नरः स्तूयमानः श्रवणमिदमघोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारि शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल विषहरेण हरप्रियेण कंठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः।